दत्यानामादिदेशः स्वाहा इदं चण्डिकाये अद्य सर्वबलेर्दत्याः षडशीतिरुदायुधा कम्बुनां चतुरशीतिर्निर्जन्तो स्वबलेर्धृताः स्वाहा इदं चण्डिकाये कोटिवीर्याणि 50 असुराणां कुलानि वै शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया स्वाहा इदं चण्डिकाये कालकादरुदामर्या कालकेयस्तथा सुराः युद्धाय सज्जा निर्जन्तो आज्ञया त्वरिता मम स्वाहा इदं चण्डिकाये इत्याज्ञाप्या सुरपतेः शुम्भभैरवशासनाः निर्जगाम महासन्य सहस्रैर्बहुनिर्भृतः स्वाहा इदं चण्डिकाये आयन्तं चण्डिका दृष्ट्वा तत्सन्यमतिभीषणां जास्वने पुरयामास धरणी गगनान्तरम् स्वाहा इदं चण्डिकाये ततः सिंहमहानादं मतीव कृतवान् नृप घण्टास्वनेन तन्नादम् अम्बिका चोपबृंहय स्वाहा इदं चण्डिकाये धनुर्जा सिंहघण्टानां नादा पूरितदिङ्मुखा निनादेर्भीषणे काले जिज्ञ विस्तारितानना स्वाहा इदं चण्डिकाये तं निनादमुपसृत्य दत्यसन्येश्चतुर्दिश देवी सिंहस्तथा काली सरोसै परिवारिताः स्वाहा इदं चण्डिकाये एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषां भवाय नरसिंहानां मतिवीर्यबलान्विताः स्वाहा इदं चण्डिकाये ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां जयोः स्वाहा इदं चण्डिकाये यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तत्शक्तिरसुरञ्जद्धुमाजयो स्वाहा इदं चण्डिकाये हंसयुक्तविमानाग्रे साख्यसूत्रकमण्डलोः आयत ब्रह्मण शक्तिर्ब्रह्माणि सा विधीयते स्वाहा इदं चण्डिकाये माहेश्वरी भूषारूढा त्रिशूलवरधारिणी महाहिबलया प्राप्ता परिसंस्थिता शङ्खचक्र गदा सारङ्ग खड्गहस्ताभिपाजयो स्वाहा इदं चण्डिकाये यज्ञवाराहमतुलं रूपं जा बिभ्रतो हरेः शक्ति साप्याजयो तत्र वाराहिं बिभ्रति तम स्वाहा इदं चण्डिकाये नारसिंहे नृसिंहस्य बिभ्रति सदृशं वपोः प्राप्ता तत्र षडाख्येप कीर्तनक्षत्र संगते स्वाहा इदं चण्डिकाये वज्रहस्ता तथैवेन्द्रे गजराज परिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा स्वाहा इदं चण्डिकाये परिभूतस्ताभिः देवशक्तिभिः अन्यन्तामसुरा शीघ्रं मम प्रीत्याह चण्डिका स्वाहा इदं चण्डिकाये ततो देवी शरीरत्तो विनिष्कन्तातिभीषणा चण्डिका शक्तिरत्या शिवा सतनिनादिनी स्वाहा इदं चण्डिकाये सा चाह धूम्रजटिलम् ईशानाम् अपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भ निशुम्भयोः स्वाहा इदं चण्डिकाये ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितो ये चन्य दानवास्तत्र युद्धाय समुपस्थिताः स्वाहा इदं चण्डिकाये त्रैलोक्यमिन्द्रो लभतां देवा सन्तो हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छत स्वाहा इदं चण्डिकाये बलाबले पादत चेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तो मच्छिवाः पिशितेन वा स्वाहा इदं चण्डिकाये यतो नियुक्तो दत्तेन तया दिव्या शिवा स्वया शिवदूतिति लोकेऽस्मिंस्ततः साक्षातिमागता स्वाहा इदं चण्डिकाये तेऽपि श्रुत्वा वचो दिव्याः सर्वख्यातं महासुराः अमर्षापुरिता जग्मुर्यत्र कात्यायनी स्थिता स्वाहा इदं चण्डिकाये ततः प्रथममेवाग्रे सरसदृष्टिवृष्टिभिः भवत्सुरुद्धतामर्षास्तां देवी ममरारयः स्वाहा इदं चण्डिकाये सा च तन् प्रहितं बाणं शूलशक्तिपरस्परा चिच्छेदलीलयात्मात धनुर्मुक्तिर्महेश्वभिः स्वाहा इदं चण्डिकाये तस्यागतस्तथा काली शूलपातो विदारितान् खट्वाङ्गपतितांश्चारीन् कुर्वती व्यचरत्तदा स्वाहा इदं चण्डिकाये कमण्डलु जलाक्षेप हतवीर्यान् हतौजसः ब्रह्माणि चाकरोत् शत्रुं येन येन स्मधावते स्वाहा इदं चण्डिकाये माहेश्वरि त्रिशूलेन तथा चक्रेण वैष्णवे दत्याञ्जघान कौमारी तथा शक्त्यादिगोपना स्वाहा इदं चण्डिकाये ऐन्द्रे पुलिसपातेन सदसो दत्यदानवाः हेतुर्विदारिता पृथ्व्यां रुधिरौघ प्रवर्षिणाः स्वाहा। इदं चण्डिकायै। तुण्ड प्रहार विध्वस्ता दंष्टग् क्षतवक्षसः वाराहमर्त्यान्यपतंश्चक्रेण च विदारिताः। स्वाहा इदं चण्डिकायै। नखैर्विदारितांश्चन्यान् भक्षयन्ति महासुरान् नारसिंहि च चाराजो नावापूर्ण दिगम्बरा। स्वाहा इदं चण्डिकायै। चण्डट्टहासिरसुरा शिवदूत्य विदोषिताः पेतु पृथिव्यां पतितांस्तांश्च खादाथ।